श्रीरंगवीर रघुपुंगव वेदमौली गुरुवीरतेन्द्र करुणा परिणाम बोधम शेषाचले सुचिरभूत छात्र वृंदम शेषाद्रिनाथ गुरुवर्यमहं प्रपद्ये। सर्वेभ्यः नमो नमः। भगवद्गीतायां गीताभाष्यम् अनुसृत्य नवमाध्याये षट् श्लोकाः समाप्ताः। सप्तमश्लोकम् अधुना वयं पठामः। सकलेतर निरपेक्षस्य भगवतः संकल्पात् सर्वेषां स्थितिः प्रवृत्तिश्च उक्ता, तथा तत्संकल्पादेव सर्वेषाम् उत्पत्ति प्रलयमपि इत्याह। अवतारिकां प्रदर्शयति श्रीभाष्यकारः। सकलेतर निरपेक्षस्य कस्यचिदपि अपेक्षां विना सर्वेषां पदार्थानां स्थितिप्रवृत्तिः भगवत्संकल्पाधीना इति पूर्वं प्रतिपादितम्। इदानीं किं करोति इत्युक्तौ तथा सत्संकल्पादेव सर्वेषाम् उत्पत्ति प्रलयौ इत्याह। यथा भगवत्संकल्पात् सर्वेषां पदार्थानां स्थितिः प्रोक्ता, एवमेव भगवत्संकल्पाधीनं सर्वेषां पदार्थानां उत्पत्तिः, सर्वेषां पदार्थानां प्रलयञ्च भवति इति उच्यते अनेन सप्तमश्लोकेन। सर्वभूतानि कौन्तेय प्रकृतिर्यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। अयञ्च श्लोकः पूर्वमेव पाठितानि। भवन्तः वदन्ति वा? वदन्तु। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। इदं कौन्तेय कल्पक्षये सर्वभूतानि मामिकां प्रकृतिं यान्ति। मामिकां प्रकृतिम् इत्युक्तौ मच्छरीरभूतां प्रकृतिं यान्ति इत्यर्थः। हे कुन्तीपुत्र, कल्पक्षये चतुर्मुख ब्रह्मणः आयुः यदा समाप्यते तदानीं कल्पक्षयः इत्युच्यते। चतुर्युः सहस्रं तु ब्रह्मणो दिनमुच्यते इति अयं श्लोकः पूर्वं पठितः। तत्र उक्तप्रकारेण कल्पक्षये सर्वभूतानि मामिकां प्रकृतिं यान्ति। सर्वभूतानि, लोके विद्यमानानि सर्वाण्यपि वस्तूनि मामिकां प्रकृतिं मच्छरीरभूतां प्रकृतिं यान्ति इत्युच्यते। तानि कल्पादौ अहं पुनः विसृजामि। कल्पादौ कल्पस्य प्रारम्भे पुनः विसृजामि इत्युच्यते। तत्र स्थावर जंगमात्मकानि सर्वाणि भूतानि मामिकां मच्छरीरभूतां प्रकृतिं तमशब्दवाच्यां नामरूप विभाग अनर्हां कल्पक्षये चतुर्मुख अवसान समये
मत्संकल्पात् यान्ति अनेन किं ज्ञायते प्रलयं मत्संकल्पादेव भवति इति भगवता उच्यते कथं प्रलयं जायते इति अत्र प्रतिपादयति भगवान् स्थावर जंगमात्मकानि सर्वाण्यपि भूतानि स्थावर जंगमात्मकानि यानि वस्तूनि अत्र सन्ति मामिकां मच्शरीरभूताम् अनेन किं ज्ञायते प्रकृतिः अन्यैरपि अङ्गीक्रियते सांख्यादिभिरपि प्रकृतिः अङ्गीक्रियते अस्माभिरपि प्रकृतिः अङ्गीक्रियते आवयोः कः भेदः इत्युक्तौ सांख्यैः या प्रकृतिः अङ्गीक्रियते सा च प्रकृतिस्तावत् अब्रह्मात्मिका प्रकृतिः अस्माभिः या प्रकृतिः अङ्गीक्रियते सा च प्रकृतिः ब्रह्मात्मिका प्रकृतिः ब्रह्म आत्मा अस्ति प्रकृतिस्तु शरीरमस्ति अतः मामिकां प्रकृतिं मच्शरीरभूतां प्रकृतिम् इत्युच्यते मच्शरीरभूतां प्रकृतिं यान्ति इत्युक्तौ किं कुर्वन् तत्र गत्वा किं कुर्वन्ति तदानीं का अवस्था अस्ति सर्वं नश्यति वा सर्वस्यापि नष्टं भूत्वा पुनः भगवान् सृजति वा इत्युक्तौ सर्वाण्यपि वस्तूनि सूक्ष्मावस्थां प्राप्य नामरूप विभाग अनर्घ अवस्थां प्राप्य कल्पादौ पुनः यदा परं ब्रह्म सृजति तदानीं नामरूप विभाग अवस्थां प्राप्नोति इत्यर्थः तदेव अत्र उच्यते प्रकृति तमशब्दवाच्यां नामरूप विभाग अनर्घां कल्पक्षये चतुर्मुख अवसान समये मत्संकल्पात् यान्ति तान्येव भूतानि कल्पादौ पुनः विसृजामि अहम् पुनः सृष्टिं करोति भगवान् कदा करोति कल्पादौ करोति कल्पादौ यो ब्रह्माणं विदधाति पूर्वं यो वै वेदांश्च प्रहिणोति तस्मै इति श्रुतिवाक्यमपि अस्ति तदानीं तस्मिन्नेव दिने मया प्रतिपादितम् आसीदितं तमोभूतम् अप्रज्ञातम् अलक्षणम् अप्रतर्क्यम् अविज्ञेयं प्रसुप्तमिव सर्वतः ततः स्वयंभू भगवान् अव्यक्तो व्यञ्जयन् इदं महाभूतादिवृत्तौजाः प्राथुरासीत् तमोनुतः इति अयं श्लोकः मनुस्मृतौ वर्तते अन्यत्रापि प्रमाणत्वेन अयं श्लोकः स्वीकृतः अस्ति श्रीभाष्ये द्वितीयाध्याये प्रथमाधिकरणे प्रथमपादे प्रथमाधिकरणे प्रमाणत्वेन अयं श्लोकः उद्धृतः अनेन किं ज्ञायते भगवान् सृष्टिं करोति इति अनेन श्लोकेन उच्यते जलरूपेण सृष्टिं करोति प्रलयमपि जलद्वारा भवति सृष्टिरपि जलद्वारा एव भवति श्रुतिरपि यस्य अव्यक्तं शरीरम् इत्युक्त्वा अव्यक्तम् अक्षरे लीयते अक्षरं तमसि लीयते तमः आसीत् तमसा गूढमग्रे प्रोक्तम् इति च प्रलयस्य सोपानम् उच्यते अव्यक्तम् अक्षरे लीयते अव्यक्तम् अक्षरे लीयते अक्षरशब्दवाच्ये लयं प्राप्नोति अव्यक्तम् अक्षरं कुत्र लयं प्राप्नोति तमसि लयं प्राप्नोति तमः आसीत् तमः परो एकीभवति इत्यपि वाक्यमस्ति गूढमग्रे प्रकेतम् इति च अष्टमः श्लोकः प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णम् अवशं प्रकृतेर्वशात्
प्रकृतिं स्वाम् अवष्टभ्य विसृजामि पुनः पुनः भूतग्रामम् इमं कृत्स्नम् अवशं प्रकृतेर्वशात्। स्वां प्रकृतिम् अवष्टभ्य कृष्णं भूतग्रामं प्रकृतेर्वशात् अवशं पुनः पुनः विसृजामि। अत्र उच्यते स्वां प्रकृतिम् अवष्टभ्य। प्रकृतिः अष्टविधाः भवन्ति। तस्मिन्नेव दिने उक्तं कालिदासेन शाकुन्तले मङ्गलश्लोके उच्यते अष्टधा प्रकृतयः इति। स्वां प्रकृतिं बहुधा प्रकारेण परिणामः प्रकृतेः संभवति। तादृश मूलप्रकृतिम् अवष्टभ्य अष्टधा प्रकारेण परिणामं कृत्वा इमं कृत्स्नं भूतग्रामं देवः तिर्यक् मनुष्यः स्थावरः इत्याख्य भेदेन भूतग्रामं प्रकृतेर्वशात् अवशं मूलप्रकृतिः किं करोति तान् वशीकरोति। भगवतः विषये ते न चिन्तयन्ति। सर्वदा भगवतः विषये नित्यविषयः यः अस्ति तद्विषयकचिन्तनं विना ये विषयाः अनित्यभूताः वर्तन्ते तेषां विषये एव स्थितिः अस्ति पदार्थानाम्। अतः मूलप्रकृतेः वशात् स्वीयवशं दूरीकृत्य पुनः पुनः विसृजामि। पुनः पुनः तेषां सृष्टिमहं करोमि। इदानीं यस्य तावत् पुनःसृष्टिर्नास्ति सः मोक्षं प्राप्नोति। तादृशी स्थितिः नास्ति इत्युच्यते भगवता अत्र। केषां नास्ति? येषां मद्विषयकचिन्तनं नास्ति। मम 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 पादारविन्दौ ये शरणागतिं न कुर्वन्ति तेषां तावत् पुनः पुनः सृष्टिर्वर्तते। अपुनरावृत्तिस्तु नास्ति इत्युच्यते। अपुनरावृत्तिः केषां नास्ति? ये मद्विषयकशरणागतिं न कुर्वन्ति तेषां पुनरावृत्तिरेव भवति। अपुनरावृत्तिस्तु न भवति। स्वकीयां विचित्रपरिणामिनीं प्रकृतिम् अवष्टभ्य स्वकीयां विचित्रपरिणामिनीं प्रकृतिं स्वकीयां प्रकृतिम् इत्यर्थः। स्वकीयां प्रकृतिं नाम भगवतः प्रकृतिं ब्रह्मात्मिकां प्रकृतिम् इत्यर्थः। स्वकीयां विचित्रपरिणामिनीं प्रकृतिम् अवष्टभ्य अष्टधा परिणमय्य इति उच्यते। अष्टधा परिणमय्य इमं चतुर्विधं देवतिर्यं मनुष्यस्थावरात्मकं देवतिर्यं मनुष्यस्थावरात्मकं परिणमय्य इमं चतुर्विधं देवतिर्यं मनुष्यस्थावरात्मकं भूतग्रामं मदीयायाः मोहिन्यायाः गुणमय्यायाः प्रकृतेः वशात्। प्रकृतिः किं करोति? मोहम् उत्पादयति। मोहम् उत्पाद्य भगवतः विषये चिन्तनं विना अस्मान् वशीकरोति। तेन किं जायते? अस्माकं रुचिस्तावत् लौकिकविषये वर्तते, परं भगवतः विषये रुचिः न भवति।
अतः मदीयायाः मोहिन्या गुणमय्याः प्रकृतेः, प्रकृतिः गुणमयी भवति, सत्वरजस्तमोमयी प्रकृतिः भवति। अतः सत्वरजस्तमोमयी प्रकृतेः, तमोमय्याः प्रकृतेः कार्यं किम्? अस्मान् वशीकरोति खलु, तदेव कार्यम्। तेन किं जायते? अस्माकं पुनरावृत्तिरेव अस्ति, अपुनरावृत्तिस्तु न भवति। काले काले विसृजामि इत्युच्यते। एवं तर्हि विषमसृष्ट्यादीनि कर्माणि नैगृण्यादि अपादानेन भगवन्तं बध्नन्ति इत्यत्र अनेन एकः प्रश्नः अनया अवतारिकया समुत्पद्यते। विषमसृष्टिः करोति भगवान्, विषमसृष्टिं करोति। इदानीम् एकः देवः, अपरः मनुष्यः, एकः देवः अपरः मनुष्यः। एकनिमेषः। क्लास् इति उक्तवन्तः तस्मै, परं सः उपरि क्रिकेट् क्रीडति अधुना। पुत्रः आम्। देवालये कक्ष्या इति तस्य अध्यापकः यः प्रोक्तवान् इति वदति। अध्यापकः दूरवाणीं कृत्वा वदति, एतावत्पर्यन्तं नैव आगतमिति। हे क्लास् आमड। भगवान् सृष्टिं करोति। कथं सृष्टिं करोति? विषमसृष्टिं करोति। एकः देवः, अपरः मनुष्यः, अपरः तिर्यक्, अनन्तरं स्थावरम् इति सृष्टिं करोति। इदानीं सृष्टिं करोति खलु। अनया विषमसृष्ट्या नैर्घृण्यमेव खलु भवति। पक्षपातः, नैर्घृण्यम् इत्यादीनि भवन्ति। इत्यादयः दोषाः भगवतः भवन्ति। भगवान् पक्षपातं करोति। पक्षपातः नाम पार्शियालिटी। एकस्य देवसृष्टिः, मम तु मनुष्यसृष्टिः, किमर्थं तथा? एवमेव नैर्घृण्यं नाम कारुण्य अभावः, दयाभावः। दयां विना पुनः पुनः क्लेशम् उत्पादयति भगवान्। सृष्टिः करोति खलु। सर्वस्यापि उत्कृष्टसृष्टिः कुतः न कृता? केचन कस्यचित् उत्कृष्टसृष्टिः, कस्यचित् नीचसृष्टिः न उपलभ्यते। कर्माणि भगवान् किमर्थम् एवं करोति इति प्रश्नः।
तदर्थम् इयम् अवतारिका प्रदर्शिता वर्तते। सृष्टिः भगवान् नैव करोति, न केवलं सृष्टिः भगवान् करोति। भगवान् कथं सृष्टिः करोति? स्वेच्छया नैव करोति सृष्टिं, कर्मानुगुणं करोति भगवान्। पुण्यपापरूप कर्मानुगुणं भगवान् सृष्टिं करोति। सापेक्षत्वात् तथा हि दर्शयति। वैषम्य नैर्गृण्ये न सापेक्षत्वात् तथा हि दर्शयति इति एकं ब्रह्मसूत्रमस्ति। वैषम्य नैर्गृण्य दोषौ प्रसज्येते इति अस्ति। दोषद्वयं प्रसज्यते भगवतः इति प्रश्नः। तत्रापि अयं पूर्वपक्षः वर्तते। श्रीभाष्ये ब्रह्मसूत्रे द्वितीयाध्याये प्रथमपादे अन्तिमाधिकरणे तृतीयं सूत्रम्। तर्हि तत्रैव उक्तं न, तथा नास्ति। दोषस्तु भगवतः नैव सम्भवति। सापेक्षत्वात्, कर्म सापेक्षत्वात् तथा उत्कृष्ट अपकृष्ट सृष्टिः नास्ति भगवतः दोषः। कर्मणः कर्मानुगुणं सृष्टिं करोति तावदेव इति। तत्र उच्यते न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनमुदासीनम् असक्तं तेषु कर्मसु। न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु। भवतु भगवान् कर्मानुगुणं सृष्टिं करोति। सृष्टिं करोति इति भवतु, कर्मानुगुणमेव करोति नाम तत्र नास्ति विचारः। तथापि भगवान् अस्ति खलु। इदानीं सृष्टिः भगवान् करोति। अगणितघटना सामर्थ्येन, सः तु सर्वशक्तः। अगणितघटना सामर्थ्येन तत्कर्म दूरीकृत्वा कस्यचित् जनस्य समीचीनताम् उत्पादयितुं शक्यते खलु तेन। स्वेच्छया इदानीं श्रीकान्तः अस्ति। श्रीकान्तः सर्वदा कष्टमेव अनुभवति। कुतः श्रीकान्तः कष्टम् अनुभवति? अन्यः वदति भोः तस्य कर्मानुगुणं श्रीकान्तः कष्टमेव अनुभवति। ओहो, कर्मानुगुणं श्रीकान्तः कष्टम् अनुभवति, तत् भवतु नाम। तथापि भगवान् किमर्थं तूष्णीमस्ति? भगवता किमपि कर्तुं शक्यते खलु अस्मिन् विषये। भगवान् चिन्तयति चेत् एकस्मिन् सेकेण्ड् मध्ये श्रीकान्तस्य सर्वे क्लेशाः दूरीकरणीयाः भवन्ति। अवश्यं खलु, सत्यं खलु। तथापि भगवान् किमर्थं भगवन्तं बध्नन्ति? किमर्थं भगवान् एवमेव कर्मानुगुणं सृष्टिं कृत्वा कर्मानुगुणमेव कार्यं कर्तुम् अनुमतिः किमर्थं ददाति? सृष्टिः कर्मानुगुणं भवतु नाम कर्मानुगुणं कार्यं कर्तव्यं वा? तन्नापेक्षते खलु इति चेत् तत्र उच्यते न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् अस्माक असक्तं तेषु कर्मसु। धनञ्जय तानि कर्माणि उदासीनवत् आसीनं तेषु कर्मसु असक्तम्। उदासीनवत् आसीनं इडुपुलो कट्टिको ओ टक्कुनु अर्जुन तानि कर्माणि सृष्ट्याख्यं सृष्टिकारणाय यत् कर्म अस्ति तानि कर्माणि उदासीनवत् उदासीनं
यदा कर्म कार्यं करोति तदानीं भगवान् उदासीनवत् तिष्ठति। वयं स्मः, एकत्र वयं स्मः, इदानीं मार्गे वयं गच्छामः, तदानीं द्वयोः कोलाहलः एकत्र जायते। तदानीं तत्र गत्वा कोलाहलं कुर्वन्ति खलु, कोलाहलं विना स्थातुं वयं प्रयत्नं कुर्मो वा? नैव कुर्मः खलु, नैव कुर्मः। तथा वयं कुर्मो वा? न कुर्मः। तथा कुतः न कुर्मः? அதேதான் அதேதான் அந்த புத்தகம் தான். கன்ஃபார்ம் கன்ஃபார்ம் கன்ஃபார்ம். அந்த புத்தகம் தான் கன்ஃபார்ம். ஓகேங்க, எடுத்து வரேன். यथा उदासीनः तिष्ठति तथैव भगवान् अपि अस्ति। तेषु कर्मसु असक्तं कर्मणा यद् वैषम्यं जायते लोके तदानीम् उदासीनः अस्ति। वयं यदा अस्माकं असम्बन्धविषयेषु उदासीनः उदासीनत्वेन स्मः, तद्वत् भगवान् अपि उदासीनः तिष्ठति। कर्म कार्यं करोति भोः, वैषम्ये तावत् कर्म एव कारणं। मम कारणं किम् अस्ति? मया तत्र किमपि कर्तुं न शक्यते। कर्माणं कर्माणि वैषम्यं करोतु इति उक्त्वा, एवमेव विषमसृष्टिं करोतु इति उक्त्वा मध्ये गत्वा मास्तु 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 इति येन केनापि वक्तुं शक्यते वा? इदानीम् आफीस् मध्ये गच्छामः, इदानीम् आफीस् मध्ये पश्यन्तु, एवं चिन्त्यताम्, मम पिता MD अस्ति, अहं तत्र कार्यं करोमि। एकस्मिन् आफीस् मध्ये मम पिता जनरल मैनेजर अस्ति, GM अस्ति, अहं तत्र कार्यं करोमि, एवं खलु? तत्र मया सह शताधिकजनाः कार्यं कुर्वन्ति। यः जनरल मैनेजर अस्ति, कर्मचारिणः कृते एकं रूल्स् दत्तवान्, बुक्लेट्, एकं बुक्लेट् दत्त्वा अत्र अस्मिन् कार्यालये ये कार्यं कुर्वन्ति तेषां सर्वेषां रूल्स् इदं वर्तते, नियमाः, नियमावली पुस्तकं दत्तमस्ति। इमे नियमाः सर्वैरपि पालनीयाः वर्तन्ते, रूल्स् एंड रेगुलेशन्स् सर्वेषां समानमस्ति इति मम पित्रा उच्यते। इदानीं मया किं कर्तव्यमस्ति? अहं तस्य पुत्रः अस्मि, सः नियमः मया परिपालनीयो वा न वा? भवन्तः वदन्तु। अहमपि तत्र कार्यं कुर्वन् अस्मि, तद् रूल्स् एंड रेगुलेशन् परिपालनीयमेव खलु? पिता भवतां नास्ति, अन्येषां 99% इदं परिपालनीयमस्ति, केवलं भवतां नास्ति इदम् इति उच्यते वा? न। मम पित्रा उच्यते वा? नैव उच्यते। कुतः नैव उच्यते? सर्वे समानाः। भूलोके नियमाः इत्युक्तौ सर्वेषां समानाः एव। पिता एवं तेनैव रूल्स् संस्थाप्य तेनैव तद् नियमानां दूरीकरणं कर्तुं शक्यते वा? नैव कर्तुं शक्यते खलु। कर्माणि विषमसृष्टिं करोति इति नियमः केन प्रदत्ता? भगवता प्रदत्ता। कर्म आहूय कर्मानुगुणं सृष्टिं करोतु इति नियमः, अनुमतिः तेनैव दत्ता। तेनैव प्रतिपादितायाः अनुमतेः भङ्गः तेनैव कर्तुं शक्यते वा? न शक्यते खलु।
एवं तेनैव भङ्गः कर्तुं नियमस्य भङ्गः कर्तुं न शक्यते, तर्हि सः भगवान् न भवति। अतः न च निबध्नन्ति, वैषम्य दोषो वा नैर्घृण्य दोषो वा भगवतः नैव भवति। कुतः? कर्मानुगुणं सृष्टिः करोति। न च तानि विषमसृष्ट्यादीनि कर्माणि मां निबध्नन्ति, मयि नैर्घृण्यादिकं नापादयन्ति। यतः क्षेत्रज्ञानां पूर्वकृतान्येव कर्माणि देवादि विषमभावहेतवः देव तिर्यक् मनुष्य स्थावरः इति वैषम्यं कुतः जातं? पूर्वकृतेन कर्मणा जातम्। अहं तु तत्र वैषम्ये आसक्तः, तत्र उदासीनवत् आसीनः। अहं तत्र अस्मि, कथमस्मि? उदासीनवत् तिष्ठामि। यथा मार्गे द्वयोः कोलाहल समये वयम् उदासीनः स्मः, तद्वत् उदासीनः भवति भगवान्। कर्म कार्यं करोति। यतः सूत्रकारः पश्यन्तु, वैषम्य नैर्घृण्ये मया उक्तं खलु सूत्रं, न सापेक्षत्वात् तथा हि दर्शयति। एवमेव न कर्म विभागादि चेन्न अनादित्वात् उपपद्यते चाप्युपलभ्यते च, एवम् अग्रिमं सूत्रं वैषम्य नैर्घृण्येन सापेक्षत्वात् तथा हि दर्शयति इति तृतीयं सूत्रं न कर्म विभागादि चेन्न अनादित्वात् उपपद्यते चाप्युपलभ्यते इति च सूत्रं चतुर्थं सूत्रम् अस्ति तत्र। अतः कर्मानुगुणमेव सृष्टिः भवति, भगवान् स्वेच्छया सृष्टिः नैव करोति इति उच्यते नवमश्लोके। मयाध्यक्षेण प्रकृतिः अनन्तरं पश्यामः। अनेन इयं च कक्षा समाप्यते। श्वः सायङ्काले समयः पश्चात् मेसेज् करिष्यामि अहम्। एवं, धन्यवादः। धन्यवादः।